एकादश स्कंदः अथाष्टाविंशोऽध्यायः 28th chapter from श्लोका 23. एवं स्फुटं ब्रह्म विवेक हेतुभिः परापवादेन विशारदेन चित्त्वात्मसन्देहमुपारमेत स्वानन्दतुष्टो किल कामुकेभ्यः एवं स्फुटं ब्रह्म विवेकहेतुभिः परापवादेन विशारदेन चित्त्वात्मसन्देहमुपारमेत स्वानन्दतुष्टोऽखिलकामुकेभ्यः न आत्मावपुः पार्थिवमिन्द्रियाणि देवाह्यसुर्वायुजलं हुताशः मनोन्नमात्रं दिशना च सत्त्वम् अहङ्कृतिकं क्षितिरक्तसाम्यम् समाहितैकैकरणैर्गुणात्मभिः गुणो भवेन्मत्सु विविक्तधाम्नः विक्षिप्यमानैरुत किं नु दूषणम् घणैरुपेतैर्विगतैरवे किम् यथा नभो वायुमनलाम्बुभूगुणैः गतागतैर्वत्सु गुणैर्न सज्जते तथाक्षरं सत्वरजस्तमोमलैः अहं मते संस्कृति हेतुभिः परम् यथा लगो वायुमनलाम्बुभूगणैः सज्जते तथा चरं अहं मते संस्कृति हेतुभिः परम् तथापि संगः परिवर्जनीयः गुणेषु माया रचितेषु तावत् गुणेषु माया रचितेषु तावत्
मद्भक्तियोगेन दृढेन यावत् मद्भक्तियोगेन दृढेन यावत् रजो निरस्येत मनः कषायः रजोनिरस्येत मनः कषायः रजोनिरस्येत मनः कषायः तथापि सङ्गः परिवर्तनीयः गुणेषु मायार्जितेषु तावत् मद्भक्तियोगेन दृढेन यावत् रजोनिरस्येत मनः कषायः यथा मयो साधु चिकित्सितो नृणाम् मयो साधु चिकित्सितो नृणाम् यथा मयो साधु चिकित्सितो नृणाम् पुनः पुनः सन्दुदति प्ररोहन् पुनः सन्तुदति प्ररोहन् पुनः पुनः सन्तुदति प्ररोहन् एवं मनोपक्वकषाय कर्म एवं मनोपक्वकषाय कर्म एवं मनोपक्वकषाय कर्म कुयोगिनं विद्यति सर्वसङ्गम् कुयोगिनं विद्यति सर्वसङ्गम् कुयोगिनं विद्यति सर्वसङ्गम् यथा मयो साधु चिकित्सितो नृणाम् पुनः पुनः संसुदति प्ररोहन् एवं मनोपक्वकषाय कर्म कुयोगिनं विद्यति सर्वसङ्गम् कुयोगिनो ये विहितान्तरायैः कुयोगिनो ये विहितान्तरायैः कुयोगिनो ये विहितान्तरायैः मनुष्यभूतैः त्रिदशोपसृष्टैः ते प्राक्तनाभ्यासबलेन भूयः प्रार्थनाभ्यासबलेन भूयः ते प्रार्थनाभ्यासबलेन भूयः युञ्जन्ति योगं न तु कर्मतन्त्रम् युञ्जन्ति योगं न तु कर्मतन्त्रम् युञ्जन्ति योगं न तु कर्मतन्त्रम् कुयोगिनो ये विहितान्तरायैः मनुष्यभूतैः त्रिदशोपसृष्टैः ते प्रार्थनाभ्यासबलेन भूयः युञ्जन्ति योगं न तु कर्मतन्त्रम् करोति कर्म क्रियते च जन्तुः करोति कर्म क्रियते च जन्तुः करोति कर्म क्रियते च जन्तुः केनाप्यसौ चोदित आनिपातात् केनाप्यसोचोदितानिपातात् केनाप्यसोचोदितानिपातात् न तत्र विद्वान् प्रकृतौ स्थितोऽपि विद्वान् प्रकृतो स्थितोऽपि न तत्र विद्वान् प्रकृतो स्थितोऽपि निवृत्ततृष्णः स्वसुखानुभूत्या निवृत्ततृष्णः सुखानुभूय निवृत्ततृष्णः सुखानुभूय करोति कर्म क्रियते च जन्तुः केनाप्यसोचोदितानिपातात् न तत्र विद्वान् प्रकृतो स्थितोऽपि निवृत्ततृष्णः सुखानुभूय तिष्ठन्तमासीनमुत व्रजन्तम् तिष्ठन्तमासीनमुतव्रजन्तम् शयानमुक्षन्तमदन्तमन्नम् शयानमुक्षन्तमदन्तमन्नम् स्वभावमन्यत् किमपीह मानम् स्वभावमन्यत्किमपीहमानम् आत्मानमात्मस्तमदिल्न वेद आत्मानमात्मस्तमदिर्न वेद आत्मानमात्मस्तमदिर्न वेद तिष्ठन्तमासीनमुतव्रजन्तम् शयानमुक्षन्तमदन्तमन्नम् स्वभावमन्यत्किमपीहमानम् आत्मानमात्मस्तमदिर्न वेद यदि स्वपश्यत्यसद् इन्द्रियार्थम् नानानुमानेन विरुद्धमन्यत्
प्राणानुमानेन विरुद्धमन्यते प्राणानुमानेन विरुद्धमन्यते न मन्यते वस्तुतया मनीषी स्वाप्नं यतोत्थाय तिरोदधानम् नानानुमानेन विरुद्धमन्यते न मन्यते वस्तुतया मनीषी स्वाप्नं यतोत्थाय तिरोदधानम् पूर्वं गृहीतं गुणकर्मचित्रम् अज्ञानमात्मन्य विविक्तमङ्ग निवर्तते यत्पुनरीक्षयैव न गृह्यते नापि विसृज्य आत्मा पूर्वं गृहीतं गुणकर्मचित्रम् अज्ञानमात्मन्यविदितमङ्गं निवर्तते तत्पुनरीक्षयैव न गृह्यते नापि विसृज्यात्मा यथा हि बाणोरुदयोर्चक्षुषा तमो निहन्यान तु सद्विधत्ते एवं समीक्षा निपुणा सती मे अन्यात मिश्रं पुरुषस्य बुद्धेः एवं समीक्षा निपुणा सती मे अन्यातमिश्रं पुरुषस्य बुद्धेः एष स्वयं ज्योतिरजो प्रमेयः महानुभूतिः सकलानुभूतिः एको द्वितीयो वचसा विरामे एनेशिता वागवतश्चरन्ति एतावानत्मसम्मोहः यत्ति कल्पस्तु केवले आत्मनृते स्वम् आत्मानम् अवलम्बो न यस्य हि अवलम्बो न यस्य एतावानात्मसम्मोहः यदि कल्पस्तु केवले आत्मनृते स्वम् आत्मानम् अवलम्बो न यस्य यन्नामाकृतिभिर्ग्राह्यम् पञ्चवर्णम् अबाधितम् व्यर्थेनापि अर्थवादोऽयं द्वयं पण्डितमानिना यो
योगिनः पक्वयोगस्य युञ्जतः काय उत्थितैः उपसर्गैः विहन्येत तत्रायं विहितो विधिः योग साधारणा काचित् आसनैर्धारणान्वितैः तपो मंत्र औषधै काचित् उपसर्गान् विनिर्दहे कांश्चित्तमानुध्यानेन नाम संकीर्तनादिभिः योगेश्वरानुवृत्त्या वा हन्यादशुभदाक्षणैः केचिद्देहमिमं धीराः सुकल्पं वयसि स्थिरम् विधाय विविधोपायैः अत युञ्चति सिद्धये न हि तत्कुशलादित्यं ददायासो ह्यपार्थकः अन्तवत्वात् शरीरस्य फलस्येव वनस्पतेः योगं निषेवतो नित्यं कायस्य कल्पतामि यात् तच्छ्रद्धदान्नमतिमान् योगमुत्सृज्य मत्परः योगचर्यामिमां योगी विचरन् मदपाश्रयः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे
अष्टाविंशोऽध्यायः। श्रीमद्भागवते